ॐ श्रीलक्ष्मीनृसिंहस्तोत्रम्। श्रीमत्पयोनिधिनिकेतनचक्रपाणे भोगीन्द्रभोगमनिरञ्जित पुण्यमूर्ते योगीश शाश्वतशरण्य भवाब्धिपोता लक्ष्मीनृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्ररुद्रमरुदर्क किरीटकोटि सङ्गट्टिताङ्घ्रि कमलामलकान्तिकान्ता लक्ष्मीलसत्कुच सरोरुह राजहंसा लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारघोरगहने चरतो मुरारे मारोग्रभीकरमृगप्रवरार्दितस्य आतस्य मत्सरनिदागनि पीडितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलं सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देवकृपया परमागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाला वक्रग्रहग्रसन निग्रहविग्रहस्यां व्यग्रस्य रागरसनोर्मिनिपीडितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारवृक्षमगबीजमनन्तकर्म शाकाशतङ्करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलितं पततो दयालो लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारसर्पगणवक्त्रभयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्ते नागारिवाहनसुधाब्धिनिवास सौरे लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारदावदहनातुर भीकरोरुज्वालावलीभि रतिदग्ध तनूरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्धबडिस्यार्ध जशोपमस्यां प्रोत्कण्डितप्रचुरतालुकमस्तकस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघाता निष्पिष्टमर्मवपुष सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविकमहाधनस्य चोरैः प्रभो बलिभिरिन्द्रियनामधेयैः मोहान्धकूपकुहरे विनिपातितस्य लक्ष्मीनृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो वैकुण्ठकृष्ण मधुसूदन पुष्कराक्षा ब्रह्मण्य केशव जनार्दन वासुदेवा। देवेश देहि कृपणस्य करावलम्बं यन्माययोज्जितवपुः प्रचुरप्रवाहमग्नार्धमत्र निवहोरु करावलम्बं लक्ष्मीनृसिंहचरणाब्ज मधुव्रतेन स्तोत्रं कृतं सुखकरं भुवि शङ्करेण। इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीमच्छङ्कराचार्य विरचितं श्रीलक्ष्मीनृसिंह करावलम्बस्तोत्रम्।